దుర్గాష్టమి దుర్గాష్టమి మహాపర్వదినం ఈరోజు అమ్మవారు పులివాహన కనకదుర్గాదేవి అవతారంలో ఈరోజు దర్శనమిస్తోంది. ప్రతి సంవత్సరం కూడా యాగా రాంబాబు గారి దంపతులు, శ్రీ యాగా రాంబాబు గారు శ్రీమతి వెంకట లక్ష్మీ దంపతులు, శ్రీ చిన్న లక్ష్మీనారాయణ గారు శ్రీమతి రమాదేవి దంపతులు సందర్భంగా అమ్మవారికి అత్యంత విశేషమైన लक्ष्मीनारायण धर्मपत्नी रमादेवी नागकृष्ण चैतन्य नागमणि गोत्र श्रीनिवास धर्मपत्नी आदर्श शरीर आरोग्य सिद्ध्यर्थम पुत्रिकायाः महेश्वर नक्षत्र सिंहराज साईराम कुमार उन्नत व्यापार श्रीमती पूर्णा लक्ष्मी दुर्गा सुरकन्या हस्ता नक्षत्र कन्याराशो सुदत्तचरणेन यजमानस्य पुत्रस्य आदित्यवर्धना कृष्णाशरण नक्षत्र मकरराशु द्वितीय शरणेन यजमानस्य अमृतभागवतस्य वीरराजनामदेस्य धर्मपत्नी लक्ष्मी राम सुनीतारामयोग्याः जय श्री विनय नामदेस्य पार्थु श्री भार्गव नामदेस्य सत्यवेणी नामदेस्य श्रीराम ऑनलाइन सर्विस व्यापाराभिवृद्ध्यर्थं सहकुटुम्बानां शान्तिर्योगायोग्य ऐश्वर्याभिवृद्ध्यर्थं नमस्कार शुभयुक्तवान् मम अस्माकं सह कुटुम्बानां क्षेम स्थैर्य धैर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मम गृहे धनलक्ष्मी धान्यलक्ष्मी धैर्यलक्ष्मी संतानलक्ष्मी मोक्षलक्ष्मी साम्राज्यलक्ष्मी आदिलक्ष्मी विजयलक्ष्मी मम सह कुटुम्बानां संपूर्ण देह आरोग्य फल सिद्ध्यर्थं जातक वशात्तु गोचार वशात्तु जन्मलग्न वशात्तु नामलग्न वशात्तु जन्मराशि वशात्तु नामराशि वशात्तु ये ग्रहाः अनिष्ट स्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यन्त हानिं मम अपमृत्यु परिहार द्वारा आयुष्य अभिवृद्ध्यर्थं वर्तक वाणिज्य व्यापार व्यवसाय उद्योग अभिवृद्ध्यर्थं दृष्टिदोष दुर्दोष समस्त पीड़ा परिहारार्थं श्री महाकाली श्री महालक्ष्मी श्री महासरस्वती पुलिवाहन कनकदुर्गा परादेवता प्रीत्यर्थं देवी शरन्नवरात्र दीक्षा नवम दिवस सायं समये श्री सूक्त विधारेण ललिता सहस्र दुर्गा अष्टोत्तर कुंकुम पूजार्थं मदर्थं भवन्तः कुर्वन्तु।
तस्य वरादविधानसन्तमायान्त रायास्य भाषा लक्ष्मी स्नानं समर्पयामि मस्तौ उभयतुमादेवफलतीर्थस्य मनादः प्रातर्भूतोऽस्मराश्रेष्ठं कीर्तनद्यं ददातु मे वस्त्रं समर्पयामि शुद्धवासामराज्येष्ठामलक्ष्मीर्नास्याम्यहम् अभूतमसमृद्धं च सर्वान्नमधमे गृहाणोरामरादेवीर्नः कंसं समर्पयामि अन्नद्वारान्तरादर्शां नित्यमुष्टाङ्गरीशनीम् ईश्वरीकं कर्मभूतानां तामेयो भक्पये श्रीयोरामरादेवीर्नः आभरणं समर्पयामि कन्दमरप्रजाभूरामैरं नर्तमाश्रियं वासीमेवे मातरं दत्तमादेवीर्नः अलंकारार्थं हरिद्रकुकुमे पूजयामि हमरो बड़ा श्रीमात्रे नमः श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः श्रीमात्रे नमः श्रीमात्रे नमः ओम श्रीमाता श्री महाराज्ञी श्रीमत्सिंहासनेश्वर्यै नमः ओम जगद्गुरुवन्द संभूता देवकार्य समुद्रताय नमः ओम उद्योद्भाव सहस्राभा चतुर्बाहु समन्विताय नमः ओम रागस्वरूपाध्यात्म्या क्रोधाकाराङ्कुशोत्तराय नमः ओम मनोरूपेक्षु गोदंडा पंचब्रह्मास्त्रसारिकाय नमः ओम निदानप्रभापूर्ण नक्षत्रब्रह्माण्डमलाय नमः ओम सप्तकाशोदपुन्नागसौगन्धिकसरस्वताय नमः ओम कुरुगङ्गमरिश्रेणी कनत्कोटीरमण्डिताय नमः ओम अष्टभेचन्द्रगन्धराजाधनकस्तरशोभिताय नमः ओम मुखचन्द्रकलिङ्गाभामृगनाभिविशेषिताय नमः ओम वदनस्तरमाङ्गल्यगृहधोरणिजिकाय नमः ओम वक्रलक्ष्मीपरिवाहचरणेनाभरोजनाय नमः ओम नवजन्मपुष्पाभानासा गन्धपदान्ताय नमः ओम ताराकान्तरस्कारी नासा भरणभासुराय नमः ओम कदम्बमञ्जरी कृप्तकन्नपूर्णमनोहराय नमः ओम कादम्बरिपदे भूततपनोडुपमण्डलाय नमः ओम पद्मरागशिलादर्शा परिभाविकपालभूय नमः ओम नवरुद्रवन्नश्रीनट्टारी रतनतनाय नमः ओम शुद्धविद्याङ्कुरागानाद्वितिभद्रत्रियोद्गुराय नमः ओम कर्पूरवीलिकामोदा समाकर्षद्दिगन्धराय नमः ओम निजसल्लाभमाधुर्यमृतच्चकर्षभ्यो नमः सदामुखः भद्रपदन्तस्तन्मादनमस्तकः चंद्रभागा अपां पुष्पं एवं वेदायतनवान् भवति अग्निर्वायतनवान् आयतनवान् भवति आयतनवान् भवति योपामायतनं वेदा वायुर्वा अपामायतनम् आयतनवान् भवति वायोरायतनं वेदा आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेदा